श्री विष्णु सहस्रनाम स्तोत्र संपूर्णः। ॐ श्री परमात्मने नमः। श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः। समस्तभूतानादिभूताय भूभृते अनेकरूपरूपाय वैष्णवे प्रभवैष्णवे। वैशम्पाय उवाच श्रुत्वा धर्मन स्वेषेण पावनानि च सर्वेशः। युधिष्ठिरः शान्तनं पुनरेवाभयभाषत। युधिष्ठिर उवाच किवेकं दैवत्यं लोके किं वापेयकं परायणं स्तुवन्तः कं चर्णतः प्रार्म्योयुर्मानवाशुभम्। को धर्मः सर्वधर्माणां भवन्तः परमो मतः। किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमतं पुरुषोत्तमं स्तुवन् नाम सहस्रेण पुरुषाः सततोऽस्ति स्थिताः। तमेव चर्चयन् नित्यं भक्ता पुरुषामययं ध्यायं स्तुवं नमस्यव्यं यजमानस्तवमेवेच्च। अनादिनिधनं विष्णु सर्वलोकं महेश्वरं लोकाध्यक्षं स्तुवं नित्यं सर्वदुःखातिगो भवेत्तं। ब्रह्मण्यं सर्वधर्मयज्ञ लोकानां कीर्तिवर्धनं लोकनाथमहा अद्भुतं सर्वभूतबहुदुयितम्। एष मे सर्वधर्माणां धर्मोऽधिकमतमो मतम्। यद्भक्त्या पुण्डरीकाक्षं स्तरवैरचैनर्या सदा परमयो महत्तेजः परममयो महत्तपः पद्ममयो महब्दब्रह्मा परमयः परायणं पवित्रानापवित्रं यो मङ्गलामाच मङ्गलं दैवतं देवतानाच भूतानायोपिता। यतः सर्वभूतानि भवन्त्यादियुगागमे यस्मिच्च प्रलयः यान्निति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नामे सहस्रनामे शृणु पापभयापहम। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वः विष्णु वषट्कारो भूतभव्य भवत् प्रभुः भूतकृद भूतभव भावो भूतात्मा भूतभावनाः पूतात्मा परमात्मा च उक्ताना परमागतिः। अव्ययः पुरुषः साक्षी। क्षेत्रयज्ञे अक्षरयवचः। योगो योगविधाता नेता प्रधानपुरुषेश्वरः। नरसिंहवापु श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवस्थाणुर्भूतार्निधिर्व्ययः। सम्भवो भावनाहो भर्ता प्रभावः प्रभुरीश्वरः। स्वयंभुवो शम्भुरादित्यः पुष्कराक्षो महासवनः। अनादिनिधनो दाता विधाता धातुरवुदुत्तमः। अप्रेमेयो ऋषिकेशः पद्मनाभो मरप्रभुः। विश्वकर्मा मनुषष्टा स्तविष्टः स्तविवीरो ध्रुवः। अग्रहा शाश्वतः कृष्णो रोहिताक्ष प्रतर्दनः। प्रभूतस्त्रीकगुप्तधाम पवित्रं मङ्गलपरम। ईशान्यः प्राणद प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धनवी मेघावी विक्रमः क्रमः। अनुत्तमो दुराधर्षो कृतज्ञः कृतिरात्मवान्। सुरेशः शरणशरम विश्वरेता प्रजाभवः। अह सवस्तरो व्यालः प्रत्यया सर्वदर्शनः। अजेह सर्वेशः सिद्धः सिद्धि सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनिश्रुतः। वसुरवसुमनाः सत्यः सामान्यतः स्मितसमः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा भूर्विश्वो योनि शुचिर्श्रवः अमृतः। शाश्वतास्थानुर्वरारोहो महातापः। सर्वगः सर्वविद्भानुर्विश्वकक्षेणो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदकविः। लोका अध्यक्षो सुरा अध्यक्षो धर्मा अध्यक्षो कृता कृतः। चतुर आत्मा चतुर्व्यूहः चतुर्द्रष्ट चतुर्भुजः। भार्जिर्नो भोजनः भक्तो सहिष्णुर्जगदादिचः। अनघो विजयो ज्योतः विश्वयोनि पुनर्वसु। उपेन्द्रो वामनः प्रार्शुरमेघः शुचिरुर्जितः। अतीन्द्रः संग्रह संगो भृतात्मा नियमो यमः। वेद्यो वेद्य सदा योगी विरहा माधवो मधुहा। अतीन्द्रियो महामायो महो उत्साहो महोबलाः। महाबुद्धि महावीर्यो महाशक्तिर्महायितीय। अनिर्वेश्यः वपु श्रीमान् मेयात्मा। महाद्रिक महेश्वासो महीभूता श्रीनिवासः। सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दापतिः। तिमिराचिरदमनो हंसा उपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभा प्रजापतिः अमृतः सर्वदृक्सिंह सन्धासानिन्द्यमस्थिरम अजो दुर्मशरमशास्तः श्रुत आत्मा सुरारिहा गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिष शस्क्रवी वाचस्पतिरुधाधिरिः अग्रणीर्ग्रामिणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आनर्तनो निर्तात्मा अमृतः सम्प्रमर्दनः संवर्तको रनिहलो धरणीधरः प्रसाद प्रसन्न आत्मा विश्वभृंग विश्वभृंगः सत्कर्ता सत्कृतः साधुर्जन्मो नारायणो नरः संख्येय प्रयो आत्मा इष्टः शिष्टकृच्चिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धसाधनः रसाहि वर्षभो विष्णु विकपर्वा विश्वोदर वर्धनो वर्धमानेश्वर विविक्तः श्रुतिसागरः सुबीजो दुर्धरो आगमी हेद्रो महद्दो वासुः नेकरूपो बृहद्रूपः इष्टिविशिष्ट प्रकाशनः ओजो तेजस्युदिधरः प्रकाश आत्मा प्रतापनः वृद्धपष्टो अक्षरो मन्त्रस्य चन्द्रभास्करयुति अमृतः शुदो भानुः शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथ पावनः पावनो नलः कामः कामकृत्कान्ता कामः कामप्रभत्प्रभुः युगादिकृतयुगाव्रतो नेकमायो महाशनः अदृश्यो व्यक्तरूपेश्वर सहस्रजिदनन्तजितः इष्टो विशिष्टशिष्टोष्ट शिखण्डी नहुषो वर्षः क्रोधः क्रोधकर्तः विश्वबाहुर्महिर्दः अच्युतः प्रतीर्थप्राणप्राणर्दो वासवानुजः अपां निधिरधिरनिष्ठामानप्रणात्मद तिष्ठितः स्कन्दः स्कन्दधरो धैर्यो वरदो वायुवहन वासुदेवो बृहरनुरादिदेवोः वन्दरः अशोकस्तारणस्तारः शूरः चौरिर्जर्नेश्वरः अनुकूलः शतावृत्तः पद्मिनिः पद्मिनी भीषणः पद्मनाभो विन्दाक्षः पद्मगर्भशरीरभूतः हर्विद्धो विद्धात्मा आक्षो गरुडध्वजः तुलो शर्मो भीमः मयोग्य वहि हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिजय क्षरो रोहितमार्गो हेतुर्दामोदरः शः हीधरो महाभागो। वेगवामनमिताशनः। उद्धवः शोषणो देवः श्रीगर्भः परमेश्वरः। करणकारणकर्ता कर्विता गहनगृह व्यवसायो व्यवस्थानः संस्थानः संस्थानदो ध्रुवाः। रर्मधि परमस्पष्ट तु स्पष्ट तु स्पष्टः भेषणः। रामो विरामो विराजो मार्गो नयो नयो नय वीरः शक्तिमात्मा श्रेष्ठो धर्मो धर्म विदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणद प्रणवभूतो हिरण्यगर्भः शत्रुघ्नो व्यापतो वायुर्यो ध्वज ऋतुः सुदर्शनः कालपरं षष्ठी परिग्रह उग्रः सवन्तरो सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थानु प्रणाम बीजम्यव्ययम् अर्थोऽनर्थो महाकेशो महाभोगो महाधनः अनिर्विण्णस्तनविष्टो भूधर्मयूपो महामुखं नक्षत्रनेमिर्नक्षत्रीक्षमः श्यामः समिहनः यज्ञयजो महेयजस्वर क्रतुः सत्रं सदा गतिः सर्वदक्षी विमुक्तमक्तामा सर्वज्ञो ज्ञानमुक्तमं सुव्रतः सुमुखः सूक्ष्म सुक्षोघम सुखदः मनोहरजितक्रोधो वीर बाहुर्विदादरणः स्वापनः स्वक्षो व्यापी एकात्मा नेककर्मकृत वत्सरो वत्सलो वत्सी नगर्भो धनेश्वर धर्मगुद धर्मकृत्मी सत्सत्कर्म सक्षरम् अविधाता सहस्रसुविधाता कृतलक्षणः गभस्ति नेमि सत्वः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवोशो देवभृदगुरुः उत्तरो गोपपतिर्गोप्ता ज्ञानगम्य पुरातना रीरभूतभूतभोक्ता कपीनदो भूरि दक्षिणः सोमपो अमृतः सोमः पुरजितपुरुषोत्तम विनयोग जय सत्यसन्धो दार्शार्ह सात्वां पतिः जीवो विनयति साक्षाक्षी मुकुन्दो मितविक्रमः अम्बो निधिर आत्मा होदन्ति शयोन्नतकः अजो महार्य भावायो जितामित्रः प्रमोदनः आनन्दो नन्दनः सत्यकर्मा त्रिविक्रमः हर्षि कपिलाचार्य कृतज्ञो मयदोनिपतिः महावीरो गोविन्दा सुशेषणकाङ्कदी यो गभीरो गहनो गुप्तचक्र गदाधर वेधा स्वाङ्गो जितः कृष्णो दृढसः सङ्किचतो वर्णो वर्णो वृक्षा पुष्कराक्षो महामनः भगवान् भाग महानन्दी वनमाली फलायुधिः आदित्य। आदित्यो ज्योति आदित्य। हि विष्णुर्गति सत्तमा। सुनन्दाखण्ड परशुरुद्धारणो द्रविणप्रदः। विसामासागमः साम निर्वाणं भेजमभिषक। न्यासकृच्छम शान्तो निष्ठा शान्तिः परायणम्। शुभांग शान्तिद स्पृष्टा कुमुद कौलेशाय। गोहितो गोपिर्गोपिता वृषभाषो वृषप्रियः। अनिर्वृत्ति निरात्मा संक्षिप्ता हेम कृच्छिवा। श्रीवास्तवक्षा निवासा श्रीपति श्रीमतावरः। श्रीदः श्रीशः श्रीनिवासः श्रीनिधि श्रीभवभावन। श्रीधर श्रीकरः श्रेय श्रीमाल्लोकात्रश्रयाय। पक्षसङ्गशतानन्दो नन्दी ज्योतिर्गणेश्वर। जिता आत्मा विधात्मा सत्कीर्ति संचय संशय। हर्चिस्मान हर्चिता विशुद्ध आत्मा विशोधन। विष्णुवर्धना अनिरुद्ध प्रतिरहाथा प्रदिमोमित विक्रमः। कौलिनी इंधन विरह स्वारी सूरजनेश्वर। त्रिलोकात्मा त्रिलोकेशः केशव केशिहा हरिहा। कामदेव कामपाल कामी कान्ति कृतागमः। अनिर्दिष्णु विष्णु विरोनतो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विविर्दन। ब्रह्मविद ब्राह्मणो ब्राह्मी ब्राह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महारङ्गः। महाक्रतुर्महायज्वा महायज्ञो महाहवि। शान्तवः शान्तो प्रियः पुत्र स्तुतिः स्तोतारणप्रियाः। पूर्णः पूरयिता पुण्य पुण्यकीर्तिर्रामनयः। नोजवस्तिर्धर्करो सुररेता वसुप्रदः। सुदप्रदो वासुदेवो वसुर्वसुनामा हविः। तद्गति संस्कृतिः तत्ता सद्बुद्धि तत्पारायणः। सुरसेना यदुश्रेष्ठः निवासा सूयशामून। भूतावासो वासुदेवा सर्वा सुनीलयोनलः। दर्पहा दर्पदो दर्पतो युर्धो पराजित। नकोनेकसवकङ्किनयन्ति दमनोत्तम। लोकबन्धु लोकनाथो माधव भक्तवत्सल। सुवर्णवर्णो हेमाङ्गो राचन्दनननान्दगन्धि। वीरः विषमशिन्नो ताशिरचलश्वरः। अमानी मानो मान्यो लोकस्वामी त्रिलोक्य। अमेघा मेघाधन्य सत्यमेघाधराधरः। तेजो वृद्धो युधिधरः सर्वशस्त्रभृतावरः। चतुर्मूर्ति चतुर्बाहु चतुर्विभ्यस्य चतुर्गतिः। चतुरात्मा चतुर्भाव चतुर्वेद विवेदकपात। समावर्तो निर्वत्व आत्मा दुर्जयो दुर्विक्रमा। दुर्लभो दुर्मो दुर्गो दुर्वासो दुरारहिहा। शिवांगो लोकवासा। इंद्रकर्मा महाकर्मा। कर्ता कर्मा कर्ता कमः। उद्भव सुन्दरः सुनन्दो रत्ननभा लोचना अर्को वाजसनः। शृङ्गी जयन्तिः सर्वविजयी सुवर्णबिन्दुरक्षोभय पर्वरागीश्वरेश्वरः। महारुदो महागर्दो महाभूतो महानिधिः। कुमुदः कुन्दर कुमुद पर्जन पर्जनो नील अमृता श्रोत अमृतापुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रता सिद्धः शत्रुजीवश्रता पावना सहस्राची सप्तजिह सप्तशेधा सप्तवाहना अमृता निर्घोन चिरान्तनो भयानकयुद्धधारणनाशन।